హాయ్ హలో నమస్తే, welcome to Manjula Reddy world. ఈరోజు ఫ్రెండ్ వాళ్ళ ఇంట్లో రుద్రాభిషేకం చాలా మంచిగా కన్నుల పండుగ జరిగింది. అంతా చూద్దాం పదండి. भूर्चमे सूमृतात्मे पैत्मे रथत्मे कृतं चक्षमेऽन्तर्यामत्तम ऐन्द्रवायुवत्मे मैत्रावणत्तमात्मनत्मे प्रतिप्रत्तानत्मे गृणत्मे ध्रुवत्मे वैत्वानरत्तमृतग्रहात्मे दिग्राख्यात्म ऐन्द्राग्नत्मे वैत्वदे त्वदत्मे गोप्नत्मे पात्नीवतमे वर्गित्मे वेदित्मे दित्यात्मे त्रितत्मे तमदात्मे गलसत्मे वायुव्यान्त्मे भूतवच्चमाधुनीयत्मे आग्नीद्रन्त्मे अग्नित्मे कर्मत्मे अर्कत्मे सूर्यत्मे प्राणत्मे सुमेधत्मे पृथिवीत्मे दिदित्मे दिदित्मे द्यौत्मे चक्वरीरङ्गुलयोधितत्मे यज्ञेन कल्पन्ताम् गर्भात्मे वत्सात्मे त्रियोगीत्मे पञ्चावित्मे पञ्चायुवात्मे तुर्योगीत्मे आत्मर्जवत्मे नड्वान्त्मे धेनुताम् अभानो यत्र यज्ञे कल्पतां तां वाग्यज्ञे कल्पतां यज्ञो तित्रच मे पञ्च च मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशच्च मे त्रयत्रिंशच्च मे चतस्रश्च मे अष्टौ च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशच्च मे षट्त्रिंशच्च मे चत्रिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे अष्टाचत्वारिंशच्च मे वाजच्च प्रसवच्च पिजच्च क्रतच्च सुवच्च मूर्धा च व्यष्टियच्चान्त्यायनच्चान्तच्च भुवनच्च भुवनच्चाधिपतिच्च इडादेवहूर्मनुर्यज्ञनीर्बृहत्पतिरुक्तामदानिशकं त्यजत् विश्वे देवासूक्तवाच पृथिवीमातर्मामाहिकं सें वधुमनिष्ये मा देवा अवन्तु शोभायै पितरोनु शन्नोऽस्तु द्विपदे शञ्चतुष्पदे। ॐ शान्तिः शान्तिः शान्तिः। सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो भृत्वा अत्यतिष्ठद्दशाङ्गुलं पुरुष एवेधगुं सर्वं यद्भूतैः सामानि जग्निरे छन्दागुंसि जग्निरे तस्मात् यजुस्तस्मादजायत तस्मादश्वा अजायन्त एकेचो भयादतः गावोह जग्निरे तस्मात् तस्माज्जाहुं काहूरूपादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहूराजन्यकृतः ऊरू ततश्च यद्वैश्यः पद्भ्यागुं शूद्रेन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षं तं पुरुषं महान्तम् आदित्यवर्णं तमसत्तु भारे सर्वाणि रूपाणि विचित्य धीरः नामारुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानमृतः भवति नाह यो देवेभ्य आतपति यो देवानां जनयन्तः देवा अग्रे तदब्रुवन् यस्मैवं ब्राह्मणो विद्यात् तस्य देवा असन्वशे ह्रीश्च लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्याप्तम् इष्टं मनीषाण अमुं मनीषाण सर्वं मनीषाण तच्चंयोरावृणीमहे घातं यज्ञाय घातं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिकातु भेषजं शन्नोऽस्तु द्विपदे शञ्चतुष्पदे। ॐ शान्तिः शान्तिः शान्तिः। साक्षं विश्वशम्भुवं विश्वं नारायणं देवमक्षरं परमं पदं विश्वतः परमान् नित्यं विश्वं नारायणगुं हरिं विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति पतिं विश्वस्यात्मेश्वरगुं शाश्वतगुं शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणपरो ज्योतिरात्मा नारायणपरः नारायणपरं ब्रह्मतत्त्वं नारायणपरः नारायणपरो ध्याता ध्यानं नारायणपरः यच्च किञ्चिज्जगत्सर्वं तन्वी पीता वा स्वत्यणूपमा तस्या शिखाया मध्ये परमात्मा व्यवस्थितः सशिवः स हरिस्सेन्द्र सोऽक्षरः परमस्वराट्। ऋतकुचरो गिरिष्ठाः यस्योरुषत्रिषु अधिक्षियन्ति भुवनानि विश्वा करो मात्रया तन्वामहं प्रपद्ये सुतरसितरति दुर्गाणि विश्वा पूश्च पृथ्वी बहुनोऽस्माकं भोज्यविता तनूनां पृथनां कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात्। चित्रं विन्दतेवस्तानोजसत्तद्रमणो सरस्वतीं वेदां मे श्रुणावावादमनः दैवीं वेदा सरस्वतीं प्रजां मयि सूर्यो भ्राजो ददातु। हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंस प्रचोदयात्। वाग्देव्यै च विद्महे ब्रह्मपत्नी च धीमहि तन्नो वाणी प्रचोदयात्। नीलां देवीं चरणमहं प्रपद्ये सुधरसितरसे नमः। ऋणाहि घृतवती सवितराधिपत्ये पयस्वतीरन्तिराचानोक्तुं ध्रुवादिशां विट्टपत्निघोरास्येषा यामनोता बृहस्पतिर्मातरिष्वोतु वायुस्तन्तु वानावात अभिनो गृह्णन्तु विष्टम्बोधिभगतो विष्णुपत्नीं महादेव्यै च विद्महे विष्णुपत्नी महावह तां महावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामत्वं पुरुषानहम् अश्वपूर्वां व्रतमद्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपक्वये श्रीर्मा देवी जुषतां कांसोऽस्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपक्वये श्रियम् चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुधारां वृणे। आदित्यवर्णे तव जातो वनस्पतिः तव वृक्षोत बिल्वः तस्य फलानि तपसानुदन्तु भायान्तरायाश्च तां ज्येष्ठामलक्ष्मीर्नाशयाम्यहम्। अवूतिमसमृद्धिं च सर्वां निर्णुत मे गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टां करीषिणीं तानि चक्री च वत मे गृहे निच देवीं मातरं श्रियं वासय मे कुले। आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः आर्द्रां यक्करिणीं यक्ष्मीं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं सञ्जपेत्। पद्मानने पद्मऊरु पद्मा पद्मतिर्वरुणं धनमट्टुते वैनते यसोमं बिभसोमं विरुद्रः दातसोमिनीः न क्रोधो न समाश्चर्यं न लोको नाश्वामति भवन्ति कुतुभुक्तं जपेत् सदा वर्षन्तु देववावरी दिवो ब्रस्य विद्युतः यासा पद्मासनत्ता विप्रकृतिरी पद्मपत्र लक्ष्मीर्दिव्यैर्जयेन्द्रैर्मणिः नित्यं सा पद्महस्ता ममोत्तुगृहे सर्वमाङ्गल्ययुक्तां ह्रीं सरसिजां वन्दे मुकुन्दप्रियां सिद्धलक्ष्मी मोक्षलक्ष्मी जयलक्ष्मी सरस्वतीं श्रीलक्ष्मीर्वरलक्ष्मीश्च प्रसन्ना भव सर्वदां वरां सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण सारासिजनिलये सरोजहस्ते धवलद्रां चुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरप्रसीदमख्यं विष्णुभक्तिं च मां देवीं माधवीं माधवप्रियां विष्णोप्रियतकीं देवीं नमाम्यच्युतवल्लभां। महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात्। देवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्रालप्रमदनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय रूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात्। ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्म श्रीकण्ठेश्वरस्वामिने नमः। करलिङ्गं रावणदर्पविनाशकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं विनाशकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं कुङ्कुमचन्दनलेपितलिङ्गं पङ्कजहार सुशोभितलिङ्गं सञ्चितपापविनाशकलिङ्गं। शिवलिङ्गं तत्प्रणमामि सदाशिवलिङ्गं देवगणार्चितसेवितलिङ्गं भावै भक्तिभिरेव च लिङ्गं दिनकामिनि आदिलक्ष्मि सदपालय माम् अम्बुजवासिनि देवगणाश्रितपादयुते सदपालय माम् भवभयहारिणि पापविमोचनि प्रदशास्त्रमये रते जय जय हे मधुसूदन कामिनि गजलक्ष्मी रूपेण अच्युता केशव हरिनारायण भवभयहरण वन्दित चरण भवभयहरण वन्दित चरण रघुकुलभूषण राजीवलोचन रघुकुलभूषण राजीवलोचन आदिनारा सच्चिदानंद श्री पार्वती समेत श्रीकंठेश्वर स्वामिने नमः। पत्राणि वसावसाते त्वच्चित्रेण पवित्र्यापदयद्धहनं पुरस्कारादं दिव्यपरिमळ गन्धां धारयामि हरिद्राचूर्णं कुङ्कुमचूर्णं समर्पयामि। सत्यनारायण स्वामिने नमः। वीरदेवाय नमः। ओम सत्यदेवाय नमः। ओम सत्यात्मने नमः। ओम सत्यात्मने नमः। ओम सत्यभूताय नमः। ओम सत्यभूताय नमः। ओम सत्यपुरुषाय नमः। ओम सत्यपुरुषाय नमः। ओम सत्यनाथाय नमः। ओम सत्यनाथाय नमः। ओम सत्यसाक्षिणे नमः। ओम सत्यसाक्षिणे नमः। ओम सत्ययोगाय नमः। ओम सत्ययोगाय नमः। ओम सत्यज्ञानाय नमः। ओम सत्यज्ञानाय नमः। ओम सत्यज्ञानप्रियाय नमः। सत्यज्ञानप्रियाय नमः। ओम सत्यनिधये नमः। ओम सत्यनिधये नमः। ओम सत्यसंभवाय नमः। ओम सत्यसंभवाय नमः। ओम सत्यप्रभुवे नमः। ओम सत्यप्रभुवे नमः। ओम सत्येश्वराय नमः। ओम सत्येश्वराय नमः। ओम सत्यकर्मणे नमः। ओम सत्यकर्मणे नमः। ओम सत्यपवित्राय नमः। ओम सत्यपवित्राय नमः। ओम सत्यमङ्गलाय नमः। ओम सत्यमङ्गलाय नमः। ओम सत्यगर्भाय नमः। ओम सत्यगर्भाय नमः। ओम सत्यप्रजापतये नमः। ओम सत्यप्रजापतये नमः। ओम सत्यविक्रमाय नमः। ओम सत्यविक्रमाय नमः। ओम सत्यसिद्धाय नमः। ओम सत्यसिद्धाय नमः। ओम सत्य अच्युताय नमः। ओम सत्य अच्युताय नमः। ओम सत्यवीराय नमः। ओम सत्यवीराय नमः। ओम सत्यबोधाय नमः। ओम सत्यबोधाय नमः। ओम सत्यधर्माय नमः। ओम सत्यधर्माय नमः। ओम सत्य अग्रजाय नमः। ओम सत्य अग्रजाय नमः। ओम सत्यसंतुष्टाय नमः। ओम सत्यसंतुष्टाय नमः। ओम सत्यवराहाय नमः। ओम सत्यवराहाय नमः। ओम सत्यपारायणाय नमः। ओम सत्यपारायणाय नमः। ओम सत्यपूर्णाय नमः। ओम सत्यपूर्णाय नमः। ओम सत्य औषधाय नमः। ओम सत्य औषधाय नमः। ओम सत्यशाश्वताय नमः। ओम सत्यशाश्वताय नमः। ओम सत्यप्रवर्धनाय नमः। ओम सत्यप्रवर्धनाय नमः। ओम सत्यविभवे नमः। ओम सत्यविभवे नमः। ओम सत्यज्येष्ठाय नमः। ओम सत्यज्येष्ठाय नमः। ओम सत्यश्रेष्ठाय नमः। ओम सत्यश्रेष्ठाय नमः। ओम सत्यविक्रमिणे नमः। ओम सत्यविक्रमिणे नमः। ओम सत्यधन्विने नमः। ओम सत्यधन्विने नमः। ओम सत्यवेदाय नमः। ओम सत्यवेदाय नमः। ओम सत्याधीशाय नमः। ओम सत्याधीशाय नमः। ओम सत्यक्रतवे नमः। ओम सत्यक्रतवे नमः। ओम सत्यकालाय नमः। ओम सत्यकालाय नमः। ओम सत्यवत्सलाय नमः। ओम सत्यवत्सलाय नमः। ओम सत्यवसवे नमः। ओम सत्यवसवे नमः। ओम सत्यमेघाय नमः। ओम सत्यमेघाय नमः। ओम सत्यरुद्राय नमः। ओम सत्यरुद्राय नमः। ओम सत्यब्रह्मणे नमः। ओम सत्यब्रह्मणे नमः। ओम सत्यामृताय नमः। ओम सत्यामृताय नमः। ओम सत्यवेदांगाय नमः। ओम सत्यवेदांगाय नमः। ओम सत्यचतुरात्मने नमः। ओम सत्यचतुरात्मने नमः। ओम सत्यभोक्त्राय नमः। ओम सत्यभोक्त्राय नमः। ओम सत्यशुचये नमः। ओम सत्यशुचये नमः। ओम सत्य अर्जिताय नमः। ओम सत्य अर्जिताय नमः। ॐ सत्य इंद्राय नमः। ॐ सत्यसंगराय नमः। ॐ सत्यसंगराय नमः। ॐ सत्यस्वर्गाय नमः। ॐ सत्यस्वर्गाय नमः। ॐ सत्यनियमाय नमः। ॐ सत्यनियमाय नमः। ॐ सत्यमेधाय नमः। ॐ सत्यमेधाय नमः। ॐ सत्यवेद्याय नमः। ॐ सत्यवेद्याय नमः। ॐ सत्यपीयूषाय नमः। ॐ सत्यपीयूषाय नमः। ॐ सत्यमायाय नमः। ॐ सत्यमायाय नमः। ॐ सत्यमोहाय नमः। ॐ सत्यमोहाय नमः। ॐ सत्यसुरानन्दाय नमः। ॐ सत्यसुरानन्दाय नमः। ॐ सत्यसागराय नमः। ॐ सत्यसागराय नमः। ॐ सत्यतपसे नमः। ॐ सत्यतपसे नमः। ॐ सत्यसिंहाय नमः। ॐ सत्यसिंहाय नमः। ॐ सत्यमृगाय नमः। ॐ सत्यमृगाय नमः। ॐ सत्यलोकपालकाय नमः। ॐ सत्यपालकाय नमः। ॐ सत्यस्थिताय नमः। ॐ सत्यस्थिताय नमः। ॐ सत्यदिक्पालकाय नमः। ॐ सत्यदिक्पालकाय नमः। ॐ सत्यधनुर्धराय नमः। ॐ सत्यधनुर्धराय नमः। ॐ सत्य अम्बुजाय नमः। ॐ सत्य अम्बुजाय नमः। ॐ सत्यवाक्याय नमः। ॐ सत्यवाक्याय नमः। ॐ सत्यगुरवे नमः। ॐ सत्यगुरवे नमः। ॐ सत्यन्यायाय नमः। ॐ सत्यन्यायाय नमः। ॐ सत्यसाक्षिणे नमः। ॐ सत्यसाक्षिणे नमः। ॐ सत्यसंवृताय नमः। ॐ सत्यसंवृताय नमः। ॐ सत्यसंप्रदाय नमः। ॐ सत्यसंप्रदाय नमः। ॐ सत्यवह्नये नमः। ॐ सत्यवर्णने नमः। ॐ सत्यवायवे नमः। ॐ सत्यवायवे नमः। ॐ सत्यशिखराय नमः। ॐ सत्यशिखराय नमः। ॐ सत्य आनन्दाय नमः। ॐ सत्य आनन्दाय नमः। ॐ सत्य अधिराजाय नमः। ॐ सत्य अधिराजाय नमः। ॐ सत्यश्रीपादाय नमः। ॐ सत्यश्रीपादाय नमः। ॐ सत्यगुह्याय नमः। ॐ सत्यगुह्याय नमः। ॐ सत्य उदराय नमः। ॐ सत्य उदराय नमः। ॐ सत्यहृदयाय नमः। ॐ सत्यहृदयाय नमः। ॐ सत्यकमलाय नमः। ॐ सत्यकमलाय नमः। ॐ सत्यनालाय नमः। ॐ सत्यनालाय नमः। ॐ सत्यहस्ताय नमः। ॐ सत्यहस्ताय नमः। ॐ सत्यबाहवे नमः। ॐ सत्यबाहवे नमः। ॐ सत्यमुखाय नमः। ॐ सत्यमुखाय नमः। ॐ सत्यजिह्वाय नमः। ॐ सत्यजिह्वाय नमः। ॐ सत्यदंशाय नमः। ॐ सत्यदंशाय नमः। ॐ सत्यनासिकाय नमः। ॐ सत्यनासिकाय नमः। ॐ सत्यश्रोत्राय नमः। ॐ सत्यश्रोत्राय नमः। ॐ सत्यचक्षसे नमः। ॐ सत्यचक्षसे नमः। ॐ सत्यशिरसे नमः। ॐ सत्यशिरसे नमः। ॐ सत्यमुकुटाय नमः। ॐ सत्यमुकुटाय नमः। ॐ सत्य अम्बराय नमः। ॐ सत्य अम्बराय नमः। ॐ सत्य आभरणाय नमः। ॐ सत्य आभरणाय नमः। ॐ सत्य आयुधाय नमः। ॐ सत्य आयुधाय नमः। ॐ सत्यश्रीवल्लभाय नमः। ॐ सत्यश्रीवल्लभाय नमः। ॐ सत्यगुप्ताय नमः। ॐ सत्यगुप्ताय नमः। ॐ सत्यपुष्कराय नमः। ॐ सत्यपुष्कराय नमः। ॐ सत्यधृताय नमः। ॐ सत्यधृताय नमः। सत्यभामारताय नमः। सत्यभामारताय नमः। ॐ सत्यगृहरूपिणे नमः। ॐ सत्यगृहरूपिणे नमः। ॐ सत्यप्रहरण। ॐ सत्यप्रहरण आयुधाय नमः। आयुधाय नमः। रमादेवी समेत। रमादेवी समेत। सत्यनारायण स्वामिने। सत्यनारायण स्वामिने नमः। अष्टोत्तरशतसङ्ख्यया। अष्टोत्तरशतसङ्ख्यया। पुष्पपूजां समर्पयामि। पुष्पपूजां समर्पयामि। ईश्वराय नमः। ॐ महेश्वराय नमः। ॐ पिनाकिने नमः। ॐ पिनाकिने नमः। ॐ शशिशेखराय नमः। ॐ शशिशेखराय। ॐ विरूपाक्षाय नमः। ॐ विरूपाक्षाय नमः। ॐ कपर्दिने नमः। ॐ कपर्दिने नमः। ॐ नीललोहिताय नमः। ॐ नीललोहिताय नमः। ॐ शङ्कराय नमः। ॐ शङ्कराय नमः। ॐ शूलपाणये नमः। ॐ शूलपाणये नमः। ॐ खट्वाङ्गिने नमः। ॐ खट्वाङ्गिने नमः। ॐ विष्णुवल्लभाय नमः। ॐ विष्णुवल्लभाय नमः। ॐ शिवविष्टाय नमः। शिवविष्टाय नमः। ॐ अम्बिकानाथाय नमः। ॐ अम्बिकानाथाय नमः। ॐ श्रीकण्ठाय नमः। ॐ श्रीकण्ठाय नमः। ॐ भक्तवत्सलाय नमः। ॐ भक्तवत्सलाय नमः। ॐ भवाय नमः। ॐ भवाय नमः। ॐ ॐ शर्वाय नमः। ॐ शर्वाय नमः। ॐ त्रिलोकेशाय नमः। ॐ त्रिलोकेशाय नमः। ॐ शितिकण्ठाय नमः। ॐ शितिकण्ठाय नमः। ॐ शिवाप्रियाय नमः। ॐ शिवाप्रियाय नमः। उग्राय नमः। ॐ उग्राय नमः। ॐ कपालिने नमः। ॐ कपालिने नमः। ॐ कामारये नमः। ॐ कामारये नमः। ॐ अन्धकासुरसूदनाय नमः। ॐ अन्धकासुरसूदनाय नमः। ॐ गङ्गाधराय नमः। ॐ गङ्गाधराय नमः। ॐ ललाटाक्षाय नमः। ॐ ललाटाक्षाय नमः। ॐ कालकालाय नमः। ॐ कालकालाय नमः। ॐ कृपानिधये नमः। ॐ कृपानिधये नमः। ॐ भीमाय नमः। ॐ जटाधराय नमः। ॐ कैलासवासिने नमः। ॐ कैलासवासिने नमः। ॐ कवचिने नमः। ॐ कवचिने नमः। ॐ कठोराय नमः। ॐ कठोराय नमः। ॐ त्रिपुरान्तकाय नमः। ॐ त्रिपुरान्तकाय नमः। ॐ वृषाङ्काय नमः। ॐ वृषाङ्काय नमः। ॐ वृषभारूढाय नमः। ॐ वृषभारूढाय नमः। ॐ भस्मोद्धूलितविग्रहाय नमः। ॐ भस्मोद्धूलितविग्रहाय नमः। ॐ सामप्रियाय नमः। ॐ सामप्रियाय नमः। ॐ स्वरमयाय नमः। ॐ स्वरमयाय नमः। ॐ त्रयीमूर्तये नमः। ॐ त्रयीमूर्तये नमः। ॐ अनीश्वराय नमः। ॐ अनीश्वराय नमः। ॐ सर्वज्ञाय नमः। ॐ सर्वज्ञाय नमः। ॐ परमात्मने नमः। ॐ परमात्मने नमः। ॐ सोमसूर्याग्निलोचनाय नमः। ॐ सोमसूर्याग्निलोचनाय नमः। ॐ हविषे नमः। ॐ हविषे नमः। ॐ यज्ञमयाय नमः। ॐ यज्ञमयाय नमः। ॐ सोमाय नमः। ॐ सोमाय नमः। ॐ पञ्चवक्त्राय नमः। ॐ पञ्चवक्त्राय नमः। ॐ सदाशिवाय नमः। ॐ सदाशिवाय नमः। ॐ विश्वेश्वराय नमः। ॐ विश्वेश्वराय नमः। ॐ वीरभद्राय नमः। ॐ वीरभद्राय नमः। ॐ गणनाथाय नमः। ॐ गणनाथाय नमः। ॐ प्रजापतये नमः। ॐ प्रजापतये नमः। ॐ हिरण्यरेतसे नमः। ॐ हिरण्यरेतसे नमः। ॐ दुर्दर्शाय नमः। ॐ दुर्दर्शाय नमः। ॐ गिरीशाय नमः। ॐ गिरीशाय नमः। ॐ गिरिजेशाय नमः। ॐ गिरिजेशाय नमः। ॐ अनघाय नमः। ॐ अनघाय नमः। ॐ भुजङ्गभूषणाय नमः। ॐ भुजङ्गभूषणाय नमः। ॐ भर्गाय नमः। ॐ भर्गाय नमः। ॐ गिरिधन्वने नमः। ॐ गिरिधन्वने नमः। ॐ गिरिप्रियाय नमः। ॐ गिरिप्रियाय नमः। ॐ कृत्तिवाससे नमः। ॐ कृत्तिवाससे नमः। ॐ पुरारातये नमः। ॐ पुरारातये नमः। ॐ भगवते नमः। ॐ भगवते नमः। ॐ प्रमथाधिपतये नमः। ॐ प्रमथाधिपतये नमः। ॐ मृत्युञ्जयाय नमः। ॐ मृत्युञ्जयाय नमः। ॐ सूक्ष्मतनवे नमः। ॐ सूक्ष्मतनवे नमः। ॐ जगद्व्यापिने नमः। ॐ जगद्व्यापिने नमः। ॐ जगद्गुरवे नमः। ॐ जगद्गुरवे नमः। ॐ व्योमकेशाय नमः। ॐ व्योमकेशाय नमः। ॐ महासेनजनकाय नमः। ॐ महासेनजनकाय नमः। ॐ चारुविक्रमाय नमः। ॐ चारुविक्रमाय नमः। ॐ रुद्राय नमः। ॐ रुद्राय नमः। ॐ भूतपतये नमः। ॐ भूतपतये नमः। ॐ स्थाणवे नमः। ॐ स्थाणवे नमः। ॐ अहिर्बुध्न्याय नमः। ॐ अहिर्बुध्न्याय नमः। ॐ दिगम्बराय नमः। ॐ दिगम्बराय नमः। ॐ अष्टमूर्तये नमः। ॐ अष्टमूर्तये नमः। ॐ अनेकात्मने नमः। ॐ अनेकात्मने नमः। ॐ सात्विकाय नमः। ॐ सात्विकाय नमः। ॐ शुद्धविग्रहाय नमः। ॐ शुद्धविग्रहाय नमः। ॐ शाश्वताय नमः। ॐ शाश्वताय नमः। ॐ कण्ठपरचवे नमः। ॐ कण्ठपरचवे नमः। ॐ अजाय नमः। ॐ अजाय नमः। ॐ पाशविमोचकाय नमः। ॐ पाशविमोचकाय नमः। ॐ मृडाय नमः। ॐ मृडाय नमः। ॐ पशुपतये नमः। ॐ पशुपतये नमः। ॐ देवाय नमः। ॐ देवाय नमः। ॐ महादेवाय नमः। ॐ महादेवाय नमः। ॐ अव्ययाय नमः। ॐ अव्ययाय नमः। ॐ हरये नमः। ॐ हरये नमः। ॐ पूषदन्तविदे नमः। ॐ पूषदन्तविदे नमः। ॐ अव्यग्राय नमः। ॐ अव्यग्राय नमः। ॐ दक्षाध्वरहराय नमः। ॐ दक्षाध्वरहराय नमः। ॐ हराय नमः। ॐ हराय नमः। ॐ भगनेत्रविदे नमः। ॐ भगनेत्रविदे नमः। ॐ अव्यक्ताय नमः। ॐ अव्यक्ताय नमः। ॐ सहस्राक्षाय नमः। ॐ सहस्राक्षाय नमः। ॐ सहस्रपदे नमः। ॐ सहस्रपदे नमः। ॐ अपवर्गप्रदाय नमः। ॐ अपवर्गप्रदाय नमः। ॐ अनन्ताय नमः। ॐ अनन्ताय नमः। ॐ तारकाय नमः। ॐ तारकाय नमः। ॐ परमेश्वराय नमः। ॐ परमेश्वराय नमः। उमादेवी पार्वती समेत श्रीकण्ठेश्वर स्वामिने नमः। अष्टोत्तरशतङ्क्रिया पुष्पपूजां समर्पयामि। पद्मप्रियं पद्महत्यान् पद्माक्षेन् पद्मसुन्दरेण पद्मोद्येन पद्मोक्तेन पद्मरामप्रियं रमायण पद्मालाधरेण देव्येन पद्मिन्येन पद्मगन्धिन्येन पुण्यगन्धायन सुप्रसन्नायन प्रसादाभिमुख्येन प्रभायेन चन्द्रप्रदायन चन्द्रायण चन्द्ररूपायन चतुर्मुखायन चन्द्रसोदरिमं जिरायन विधिशिखरायन आस्त्राजन्येन पुट्येन शिवायन शिवाकर्येन सत्येन विमलायन वश्यतन्येन तुष्ट्येन दारिद्र्यनाशिन्येन प्रीतिपुष्करिण्येन शान्तायन शुक्लमान्यां भरायन श्रियेन वास्त्येन बिल्वनयन वरारोहिण वशस्विनेन सुन्दरायन मुदानुग्रयेन हरिण्येन हिमालयकन्येन धनधान्यकन्येन सिद्ध्येन स्त्रियेण सौम्यान शुभप्रदान प्रभवेश्वकदानन्दान वरलक्ष्मीन सुप्रदान हिरण्यप्राकारायण समुद्रतनायन जयायन मङ्गलादेव्येन विष्णुवक्षस्थलस्थितान विष्णुपत्येन प्रसन्नाक्षेन नारायण समार्पण दार्ढ्यध्वंसिनेन देव्येन सर्वोपद्रवनिवारण्येन मनोदुर्गान महाकाल्येन ब्रह्माशिवात्म्येन मधिकालज्ञानसम्पन्नेन भुवनेश्वरेण महालक्ष्मीन अष्टोत्तरशतां पूजां समर्पयामि। श्रियै नमः उमायै नमः भारत्यै नमः पुत्राय नमः शर्वाण्यै नमः विजयाय नमः जयाय नमः वाण्यै नमः सर्वगताय नमः गौर्यै नमः वाराग्यै नमः कमलप्रियाय नमः सरस्वत्यै नमः गुणाय नमः मायाय नमः आतङ्ग्यै नमः अपराय नमः जाय नमः शाकम्भर्यै नमः शिवाय नमः दण्डाय नमः कुण्डलिन्यै नमः वैष्णव्यै नमः क्रियाय नमः श्रियै नमः इन्द्राय नमः मधुमत्यै नमः गिरिजाय नमः सुभगाय नमः अम्बिकाय नमः ताराय नमः पद्मात्यै नमः हंसाय नमः पद्मनाभसोदर्यै नमः अपर्णाय नमः ललिताय नमः दात्र्यै नमः कुमार्यै नमः सुगवान्यै नमः जाम्बव्यै नमः सुमुख्यै नमः मित्रे नमः त्रिनेत्राय नमः विश्वरूपिण्यै नमः आर्याय नमः मृडान्यै नमः ह्रीङ्कार्यै नमः क्रोधिन्यै नमः सुधराय नमः अचलाय नमः सूक्ष्माय नमः विरात्पराय नमः शोभाय नमः सर्ववर्णाय नमः हरप्रियाय नमः महालक्ष्म्याय नमः महासिद्ध्यै नमः सदाय नमः स्वाहाय नमः मनोन्मन्ये नमः त्रिलोकमान्ये नमः उद्भूताय नमः त्रिसन्ध्याय नमः ध्रुवान्तक्ये नमः शक्त्यै नमः त्रिपादाय नमः दुर्गाय नमः ब्राह्म्ये नमः त्रैलोक्यवासिन्ये नमः पुष्कराय नमः त्रिसुताय नमः गूढाय नमः त्रिवर्णाय नमः त्रिस्वराय नमः त्रिगुणाय नमः निर्गुणाय नमः सत्याय नमः निर्विकल्पाय नमः रञ्जिन्ये नमः ज्वालिन्ये नमः मालिन्ये नमः चर्चाय नमः क्रव्यादोषविवर्गिन्ये नमः कामाक्षी नमः कामिन्ये नमः कान्ताय नमः कामदाय नमः कलहंसिन्ये नमः सलज्जाय नमः कुलहासिन्ये कुलजाय नमः प्राज्ञां प्रभाये नमः मदनसुन्दर्ये नमः वागीश्वरे नमः विशालाक्षी नमः सुमङ्गल्ये नमः काल्ये नमः महेश्वरे नमः चण्ड्ये नमः भैरव्ये नमः भुवनेश्वरे नमः नित्याय नमः सानन्दविभवाय नमः सत्यज्ञानाय नमः तमोपहाय नमः महेश्वरप्रियङ्कर्ये नमः महात्रिपुरसुन्दर्ये नमः दुर्गा परमेश्वरे नमः कुङ्कुमाष्टोत्तरपूजां समर्पयामि। देव्यै च विद्महे विष्णुपत्न्यै च धीमहि। विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात्। You must have heard several times. From me only you must have heard several times. But every time we think we are paying attention, right? We think we are mentally here, but only physically present, mentally wandering all over the world, right? What is happening in Facebook, what... Shwaraya Sadashivaya Shriman Mahadevaya Namaha. If you want your kids to be Devaya Paramatmane Ramadevi Samet. पर्याप्त्यानन्तरायाय सर्वस्तोमोऽतिरात्र उत्तममः भवति सर्वस्याप्त्यै सर्वस्य जित्यै सर्व. Yep, this is it for now. Thank you for watching. Signing off. This is Manjula Reddy from Manjula Reddy World.